अथ व्यासस्तुतिः। श्रीशं विचित्रकवितारसपूरिताशं श्रीशङ्करोरगखगेन्द्रहृदब्जवासम् आशङ्कमानजनतृप्तिकरोक्तिहासं व्यासन्नतोऽस्मि हरितोपलसन्निकाशम्। वेदान्तसूत्रपवनोद्धृतपञ्चवेदा मोदांशतोषितसुरर्षिनरादिभेदां बोधाम्बुजातलसितां सरसीमगाधां श्रीरांशितोऽस्मि शुकतातपदामखेदां। द्वैपायनो जयति यन्निजशक्तिदीपः पापाभिवर्धितकुवादितमिश्रतापः। पापाख्यदुर्भगदशाकृतितीव्रकोपः पापाद्भुतौषधिरगेश्वसनांशरूपः। इन्द्रादिदैवतहृदाख्यचकोरचन्द्रा मन्दांशुकल्पशुभजल्पितपुष्पवृन्दः वृन्दारकाङ्घ्र्युपलता गुणरत्नसान्द्रो मन्दाय मे फलतु कृष्णतरुः फलन्द्राक्। माता हितेव परिरक्षति येन गीता गीताग्र्यभारतपुराणकृता विगीता। वातांशमध्ववरदः स गिरो ममैताः ख्याताः पराशरसुतो विदधातु धाता। पारम्भवाक्यजलधेर्भुवनैकसारं स्वैरं कृतोरुविधवेधपथः प्रचारम्। आरञ्जितामरजनं सुखचिच्छरीरं धीरं स्मरामि हृदि सत्यवती कुमारम्। भावाश्रितं यमनुसृत्य भजन्ति देवाः सेवारथाशमुनयः कवयो नृदेवाः। यो वासुदेववपुरस्य महानुभावान् श्रीवाधरायण हरेर्न गृणीत को वा। ज्ञानं प्रदेहि भवदागमवार्ध्यधीनं श्रीनन्दसूनुपदभक्तिनदीनिदानम्। आनन्दतीर्थवरदोक्षमहाध्वनीनं दीनं बधर्यधिपते कुरु माममानम्। वासिष्ठवंशतिलकस्य हरेर्मनोज्ञं दोषौघखण्डनविशारदमष्टकं ये दासाः पठन्त्यनुदिनं भुवि वादिराज धीसंभवं परिभवो न दिशासु तेषाम्। इति श्रीभाविसमीरवादिराजतीर्थ श्रीचरणविरचिता व्यासस्तुतिः।